फरवरी मासस्य बौद्धिकसत्रस्य अद्य दिवसः अस्ति। वयं सर्वेपि बौद्धिकसत्रे उपस्थिताः स्मः। भवतां समेषां संस्कृतानुरागिणां, संस्कृतमातुः पुत्राणां, संस्कृतसेवकाणां, संस्कृत संस्कृतानुरागिणां हार्दं स्वागतम् अस्ति अस्मिन् बौद्धिकसत्रे। मित्राणि, भवन्तः जानन्ति अस्माकम् एका प्रक्रिया अस्ति, अस्माकं देशस्य एका व्यवस्था, एका संस्कृतिः अस्ति, यत् वयं यत्किमपि कुर्मः तं प्राक् वयं मङ्गलाचरणं कुर्मः। तु मङ्गलाचरणं वक्तुम् अस्माकं मध्ये विराजमानाः सन्ति श्री वर्धन महोदयं निवेदयामि, प्रार्थयामि यत् मङ्गलाचरणं कुर्वन्तु। श्रीमान् वर्धन महोदय। हरि ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु यो नो अग्ने अरोरिवा अघायुरातीवामर्चयदिद्वयेन मंत्रो गुरुः पुनरस्तुतो अस्मानुरुक्षीष्टतन्वन्नुरुक्तैः। हरिः ओम। बहु सुंदरं, बहु शोभनं। वयं वैदिक मंगलाचरणं श्रुतवन्तः। मंगलाचरणं श्रुत्वा अस्माकं बाहि आभ्यन्तरम् उभयोः शुद्धं जातं। ततः परं ज्ञानदायिन्याः, वाग्दायिन्याः, परम्बायाः भगवत्याः सरस्वत्याः वन्दनां वक्तुं मम्पी महोदयं निवेदयामि, प्रार्थयामि यत् मातुः वन्दनां कुर्वन्तु। श्रीमान् मम्पी महोदय। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रवृता या वीणामण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शंकर प्रभृति देवै सदा गीता सा मां पातु सरस्वती भगवती निशेष जाड्यापहा शुक्लां ब्रह्म विचारसा परमा आद्यां जगन्नि वीणां पुस्तकधारिणीं अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधति पद्मासने संस्थिता वन्देश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सर्वेभ्यो पुनः नमो नमः। शोभनं, बहु सुन्दरं। ततः परं संस्थानस्य गीतिकां गातुं कुमुद महोदयां निवेदयामि, प्रार्थयामि यत् संस्थानस्य गीतिकां गायन्तु। सर्वेभ्यः नमो नमः। विचारहार
ग्राहयत् प्रतिपलमलम् निज संस्कृतिं जनमोहिनी संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् वसुधादिकविकमनीय रचना सारकङ्गो भवभूति पञ्चम वेद भारत भाव भावना चन्दिरम् कवि कालिदास कला कलापं दर्शयत् कवि संश्रितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकम् पुरुषार्थपथसंसर्जकं प्रादेशिकं भाषा प्रसारणधर्मलीनम लौकिकं बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् योगप्रयोगपुरोहिता अवरक्षकं निद्रानिमीलितचक्षुषां द्रुतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्ति नवीनकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् मेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम्। धन्यवादः। सर्वेभ्यः नमो नमः। बहु सुंदरम बहु शोभनम। ततः परम अस्माकं ग्रंथेषु लिखितं वर्तते अतिथि देवो भव। तो तादृशः देवतुल्यः अतिथयः अत्र समागताः सन्ति। अतिथीनां स्वागतं कर्तुं गीतमाध्यमेन स्वागतं कर्तुं कान्ता महोदयां निवेदयामि प्रार्थयामि यत् गीतमाध्यमेन समागतानाम् अतिथीनां स्वागतं करोतु भवती।
जी, कान्ता महोदय अत्र अस्ति वा? हा, ध्वनिः श्रूयते वा मम? कान्तामहोदय नास्ति चेत् आस्थामहोदय अस्ति। कान्तामहोदय नास्ति, अतः एकेन श्लोकेन अहं समागतानाम् अतिथीनां स्वागतं वक्तुं प्रयत्नं करोमि। पयशा कमलं कमलेन पयशा कमलेन विभाति शर मणिना बलयं बलयेन मणिना बलयेन विभाति कर शशिना च निशा निशया च शशिना निशया च विभाति नभ भवता च सभा सभया च भवान् भवता सभया च विभामो वयं भवता सभया च विभामो वयं। ततः परं सुरसुबोधा विश्वमनुज्ञा ललिता हृदया रमणीया अमृतवाणी संस्कृत भाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। ततः परम् अहम् अस्माकं प्रशिक्षकाः वर्तन्ते अमित सामवेदी महोदयाः, ते निवेद्यन्ते अतिथीनां परिचयं स्वागतं च वदन्तु भवन्तः। श्रीमन्तः श्री अमित सामवेदी महोदय। जी धन्यवादः। एक निमेष। जी इदानीं सम्यक् मम ध्वनिः श्रूयते? आम् आम् श्रूयते। चोच्यता। जी इदानीं सर्वेभ्यो नमः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण एतद् सरल संस्कृत पाठ्यक्रमयोजनायाः अङ्गत्वेन सञ्चालितानाम् अद्य प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षणस्य बौद्धिक सत्रं समाचर्यते। तो कार्यक्रमेऽस्मिन् भवतां सर्वेषामपि हार्दं स्वागतम् अभिनन्दनं च अस्ति। अद्य अस्माकं सौभाग्यं यत् अस्मिन् मध्ये समागताः संस्कृतस्य परमविदुषः एते महोदयाः बस्ती स्थितेः राजकीय महाविद्यालयस्य संस्कृत विभागे असिस्टेंट प्रोफेसर अर्थात सहायक प्रवक्ता रूपेण महोदयाः तत्र पदं समलङ्कुर्वन्ति। विद्वद्मान्याः च महोदयाः, इमे महोदयाः व्याकरणविद् पुनः विभिन्नशास्त्रेषु पारङ्गताः। तथा च अद्य अहं कार्यक्रमस्य अस्य महोदयस्य अत्र कार्यक्रमेऽस्मिन् महोदयः मुख्यवक्तारूपेण समागताः। महोदयानाम् अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। अस्माकं महोदया श्रीमन्तः अरुण पाण्डेयः महोदयाः सन्ति। एते महोदयाः संस्कृतगङ्गा इति एकं संस्थानमस्ति, सर्वे भवन्तः जानन्ति, अत्र दारागञ्जे प्रयागराजे। तो महोदयस्य अत्रापि बहुविधकक्ष्यानां सञ्चालनं भवति। वयं सर्वेपि पठामः विभिन्न यथा उपनिषदम् अस्ति, पुनः छन्देषु कक्षा भवति, पुनः विभिन्न अर्थात् व्याकरणम् इत्यादिकम् एतत् सर्वं भवति। सम्प्रति महोदयः राजकीयमहाविद्यालये असिस्टेण्ट् प्रोफेसर् रूपेण पदम् अलङ्कुर्वन्ति। महोदयस्य पुनः अहं वाक्पुष्पैः स्वागतम् अभिनन्दनं च करोमि। एतस्मिन् क्रमे एव सत्रस्य प्रेरणादायकानाम् अस्मत् संरक्षकाणां मान्यनिदेशकानां श्रीमन्तः विनय श्रीवास्तव महोदयानां हार्द स्वागतम् अभिनन्दनं च करोमि। एवञ्च संस्थानेन सञ्चालितायाः समग्र सम्भाषणयोजनायाः याः पर्यवेक्षणं करोति तादृशयोजना सर्वेक्षिकायाः डॉक्टर चन्द्रकला शाक्या महोदयायाः हार्दं स्वागतम् अभिनन्दनं च करोमि। समग्रे शिक्षणे येषां नेतृत्वे वयम् एतत् चालयामः, पुनः तादृश प्रशिक्षण प्रमुखानां सुधीष्टकुमारमिश्र महाभागानामपि वयं सर्वेपि सर्वेषां पक्षतः हार्दं स्वागतम् अभिनन्दनं च करोमि। योजना समन्वयने येषां समन्वयने
वयं तथा च कक्षा प्रबन्धने प्रशिक्षक बान्धवाः कक्षां चालयन्ति। एतादृशाः श्रीमन्तः अस्माकं प्रशिक्षण समन्वयकाः श्री धीरज मैथाणी महोदयानामपि पुनश्च सुश्री राधा शर्मा महोदया दिव्यरंजन महोदयायाः अपि स्वागतम् अभिनन्दनं च करोमि। सत्र संचालने सहकृतवतोः संस्थानस्य सत्रसञ्चालने अस्माकं रञ्जीत महोदयः पुनश्च अस्माकं प्रशिक्षकमित्राणि यथा श्री गणेश द्विवेदी महोदयः पुनः डॉक्टर सत्यप्रकाश महोदयस्य अपि स्वागतम् अभिनन्दनं करोमि। पुनः अत्र ये समागताः अस्माकं छात्राः पुनश्च विभिन्न स्थानेषु ये समागताः तेषामपि स्वागतम् अभिनन्दनं च करोमि। अस्तु, धन्यवादः। धन्यवादः महोदय। तस्मिन्नेव क्रमे ये सर्वेषां स्वागतं कृतवन्तः तादृशाः अस्माकं मित्रवर्याः मान्याः सामवेदी महोदयम्, अमित सामवेदी महोदयानामपि अहं स्वागतम् अभिनन्दनं करोमि। ततः परं यदिनो संस्कृता वाणी यदिनो संस्कृतं मनः यदिनो संस्कृता दृष्टिः संस्कृताध्ययनेन किम्। तो ततः परमहम् अनुभवं वक्तुं कक्षायाः अनुभवं वक्तुं भूमिका महोदयां निवेदयामि, प्रार्थयामि यत् एतस्याः कक्षायाः अनुभवं वदन्तु भवती। भूमिका महोदय। सर्वेभ्यो नमो नमः। महोदय मम ध्वनि आगच्छति? सर्वेभ्यो नमो नमः। मम नाम भूमिका अग्रवाल अस्ति। अहं संस्कृत विषये स्नातकोत्तर उपाधिं प्राप्तवती, परन्तु पूर्वं मम सामर्थ्यं संस्कृत संभाषणे सम्यक् न आसीत्। अहम् आधुनिक तकनीकी विकास द्वारा तथा उत्तर प्रदेश संस्कृत संस्थानं लखनऊ द्वारा संचालित सतत ऑनलाइन द्वितीय स्तरीय संस्कृत शिक्षण कक्षां स्वीकरोमि। संभाषणे मम गतिः शनैः शनैः वर्धते। अधुना किञ्चित् संस्कृत संभाषणं करोमि। माननीय मुख्यमंत्री योगी आदित्यनाथस्य कृपया उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन संस्कृत कक्षाः सर्वत्र प्रतिमासं सञ्चाल्यन्ते। बहवः जनाः संस्कृतम् ऑनलाइन कक्षा माध्यमेन पठन्ति। मम प्रशिक्षकः डॉक्टर सत्यप्रकाश मिश्रः सरलतया अस्मान् पाठयन्ति। संस्थानस्य एतत् शिक्षणकार्यम् अति सराहनीयम्। अहं संस्कृतं किमर्थं पठेयम्? अहं संस्कृत भाषा आत्मसन्तुष्टकं भारतीय संस्कृति रक्षार्थं च पठामि। संस्कृत भाषां प्राचीन भाषा वैज्ञानिक भाषा अस्ति। देशे विदेशे च जनाः संस्कृत भाषां पठन्ति। अहं संस्कृते वस्तूनां जानामि। अहं संस्कृत भाषा व्यवहारं किञ्चित् करोमि। संस्कृत भाषा देववाणी उच्यते। चत्वारः वेदाः योगः वैदिक शास्त्र नाट्यशास्त्रम् आयुर्वेदः इत्यादि संस्कृते एव वर्तन्ते। भारतस्य विकासाय संस्कृते एव विपुल ज्ञान राशिः समुपलभ्यते। विदेशी आक्रान्तारः भारतस्य अपूर्वं ज्ञान सम्पत्ति विनाशाय एव नालन्दी विश्वविद्यालयं विनाशितवन्तः। अधुना संस्कृत भाषायाः अध्ययन वयं पुनः भारतं विश्वगुरुं कर्तुं शक्नुमः। अहं संस्थान द्वारा संचालित ऑनलाइन संस्कृत कक्षां पुनः पठामि। प्रत्येकवारं मम कृते नूतनं ज्ञानं भवति। संस्कृते मम रुचि वर्धते। मम संस्कृत ज्ञाने आत्मविश्वासः वर्धते। संस्कृताय मम जीवनम् अस्ति। जयतु संस्कृतं, जयतु भारतम्। धन्यवाद महोदय। बहु सुन्दरं, बहु शोभनं। ततः परं यस्मिन् देशे वयं निवासं कुर्मः तस्य देशस्य देशभक्ति गीतं गातुम् अहं भूमिकां महोदयां निवेदयामि, प्रार्थयामि यत् भारत मातुः उपरि यत् गीतमस्ति देशभक्तिगीतं तद्गीतं भवती गायन्तु इति। भूमिका
मोनिका मोनिका महोदय जी मोनिका जी। सर्वेभ्यः नमो नमः। महोदय मम ध्वनि स्पष्ट भवति? आमां श्रूयते श्रूयते। मम नाम मोनिका अस्ति। शक्ति समृतं शक्ति समृतं शक्तियुक्ति समृतं भवतु भारतं। शक्तियुक्ति समृतं भवतु भारतं। भारतं भारतं भवतु भारतं। भारतं भारतं भवतु भारतं। शस्त्रधारकं शास्त्रधारकं शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतं। शस्त्रशास्त्रधारकं भवतु भारतं। भारतं भारतं भवतु भारतं। भारतं भारतं भवतु भारतं। रीति संस्कृतं नीति संस्कृतं रीति संस्कृतं नीति संस्कृतं रीति नीति संस्कृतं भवतु भारतं। रीति नीति संस्कृतं भवतु भारतं। भारतं भारतं भवतु भारतं। कर्मनैष्ठिकं धर्मनैष्ठिकं कर्मनैष्ठिकं कर्मधर्मनैष्ठिकं भवतु भारतं। कर्मधर्मनैष्ठिकं भवतु भारतं। भारतं भारतं भवतु भारतं। भारतं भारतं भवतु भारतं। भक्तिसाधकं मुक्तिसाधकं भक्तिसाधकं मुक्तिसाधकं भक्तिमुक्तिसाधकं भवतु भारतं। भारतं भारतं भवतु भारतं। भारतं भारतं भवतु भारतं। भवतु भारतं भवतु भारतं। धन्यवादाः सर्वे जनाः। बहुशोभनं बहुसुन्दरं। यस्य भारतस्य गानं वेदाः देवाश्च कुर्वन्ति। अहमपि एकं गीतं गायामि। अहमपि एक स्माल् गीतं गायामि। माइक में जयति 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 भारत माता। जयति जयति भारत माता। सकल लोकविद्या नत जन सुहृदा। जयति जयति भारत माता। भारत माता भारत माता। सकल जीव समता साधु साधु विदिता। सकल जीव समता साधु साधु विदिता। अखिल लोल प्रणीता परमानंद समुदिता। अखिल लोल प्रणीता परमानंद समुदिता। जयति जयति भारत माता। जयति जयति भारत माता माता। थैंक यू। धन्यवाद। पुनः अनुभवं वक्तुम् अहं प्रवीण त्रिवेदी महोदयं निवेदयामि प्रार्थयामि यत् भवन्तः अनुभवं वदन्तु। प्रवीण महोदय। आं महोदय। वदतु। सर्वेभ्यः आदरणीयेभ्यः नमस्कारः। अहं गतमासात् उत्तरप्रदेश संस्कृतसंस्थानस्य कक्षां कुर्वन् अस्मि। तथा च
मम प्रशिक्षकः अतीव सरलतया सुगमतया सुंदरं च पाठयति। मम बहु रुचि वर्तते, अतः संस्कृत संभाषणे मम रुचि अस्ति। यदि तर्हि विभक्ति अव्यय इत्यादि बिंदूनां पाठनं नाना प्रकारेण अतीव उत्तमतया वयं पठामः, तथा अस्माकम् अनुभवः अपि बहु वर्धमान अस्ति। अन्ते अहं संस्थानस्य कृते एव मम प्रशिक्षक महोदयस्य कृते बारंबारं बहुशः धन्यवादं ज्ञापयामि। नमस्कार, धन्यवादश्च। धन्यवादाः। इतः परम् अहं महोदयां निवेदयामि यत् हास्यकणिकां वदतु। नमो नमः सर्वेभ्यो। संस्कृतम् अध्ययनं कुर्वन्तः जनाः अतीव नीरसाः भवन्ति इति जनानां, परन्तु सर्वे जानन्ति एषा कल्पना सम्यक् नास्ति। हास्यकणिका तु मम प्रियविषयः अपि अस्ति, तथा हास्यकणिकया द्वारा कृतः अभ्यासः अपि अधिकतया स्मर्यते। अतः अहं डॉक्टर विदुषी अग्रवाल अद्य हास्यकणिकां श्रावयामि। लोके पति पत्नी विषये हास्यकणिका तु सर्वप्रिया मनोरंजका च अस्ति, अतः अहं पति पत्नी विषये हास्यकणिकां श्रावयामि। यथा चलचित्र निर्मातारः चलचित्रे पूर्वम् अस्वीकरणम् इत्युक्ते डिस्क्लेमर अपि दर्शयन्ति यत् मूवी में दिखाए गए पात्रों का असली जिंदगी में किसी से कोई संबंध नहीं है, तथैव अहम अपि एकत्र अस्वीकरणं मत्र दत्तवती। डिस्क्लेमर अथवा अस्वीकरणम् अस्ति, एषा हास्यकणिका केवलं मनोरञ्जनार्थम् अस्ति, कस्याचित् व्यक्तिगत जीवने सह कोऽपि संबंध नास्ति। हिंदी भाषाया कक्षा आसीत्, शिक्षिका उदासीना आसीत्, पत्याः सह युद्धं कृत्वा आगता। छात्रा उक्तवन्तः, महोदय अद्य किं पाठिष्यति? शिक्षिका उक्तवती, क्रोधं मा आनयतु, अधुना सर्व पति विषये निबन्ध लिखन्तु। पति विषयं श्रुत्वा सर्वे बालकाः भयभीताः अभवन्। एकचतुरः छात्रः भीत्वा किञ्चित् लिखित्वा दर्शयति। किं लिखति? पति एक गृहस्थ प्राणी अस्ति, एषः सर्वेषां गृहे प्राय लभ्यते। एतान् पालयन्तु पूर्णतया अधिकारं महिला। तस्य द्वे नेत्रे स्तः, येन सह मौनं भूत्वा इति पश्यति। तस्य द्वौ कर्णौ अपि स्तः, याभ्यां केवलं भार्यां तर्जनं शृणोति। तस्य एकः मुखः अपि अस्ति, तस्य उद्घाटनाय प्रतिबन्धः अस्ति। तस्य एका नासिका एव अस्ति। पत्युः द्वौ प्रकारे स्तः। जोरुका गुलाम, एषा प्रजाति अस्माकं देशे बहुल्येन प्राप्यते। जोरू के बादशाह, एषा प्रजातिः शनैः शनैः विलुप्यते। अतः सर्कारः यथाशीघ्रं तस्य संरक्षणार्थं बादशाह पति संरक्षणं नामकम् अभियानं चालयेत्। एतां प्रार्थना सर्वपत्यैः कुर्वन्ति। धन्यवादः। नमो नमः सर्वेभ्यो। शोभते। भवत्याः हास्यकणिकां श्रुत्वा वयं गदगदाः प्रसन्नाः। इतः परं येषां श्रोतुं ईदृशाः ज्ञानवृद्धाः, बलवृद्धाः, यशवृद्धाः, मान्यमान्याः, कृतधियाः, कृतभूरिपरिश्रमाः, व्याकरण दक्षाः, व्याकरण विद्वांसः, मान्याः प्रोफेसर अरुण पांडे महोदयाः विद्यन्ते। महोदयाः निवेद्यन्ते, प्रार्थयन्ते यत् स्ववचोभिः अस्माकं सर्वेषां
मार्गदर्शनं कुर्वन्तु भवन्तः। अस्य कार्यक्रमस्य मुख्यवक्तारः श्रीमन्तः प्रोफेसर अत्र अस्यां सभायां समुपस्थितानां सर्वेषां विदुषाम् एकतन्त्रेण कृपया माइक म्यूट कुर्वन्तु सर्वे, ध्यानेन शृण्वन्तु इति निवेदनम्। अत्र वक्तुं माम् अवसरं दत्तवद्भ्यः सर्वेभ्यः अपि अस्मन् मित्रांसि वदामि। वस्तुतः उत्तरप्रदेश संस्कृत संस्थानम् इति संस्थया संस्कृत विकासाय संस्कृतं ये गृहे उपविश्यापि पठितुम् इच्छन्ति तेषां च अध्ययनसौकर्याय यत् कार्यं क्रियते तत् केनापि संस्थानेन समग्रे भारते तथा विधं कार्यं न क्रियते। विकासं प्रति यावत् समर्पणम् अस्याः संस्थायाः दृश्यते तावत् समर्पणं मया तु नैवावलोकितम्। अहं वस्तुतः समग्रे भारते बहुषु स्थलेषु अटनं कृतवान् अस्मि। बहुत्र संस्कृतार्थं कार्यरतानां संस्थानाम् अवलोकनमपि कृतवान् अस्मि। यद्यपि तेषामपि प्रयासाः मह्यांसः भवन्ति, महतः प्रयासान् ते कुर्वन्ति, तथापि यथा विधांश्चात्र छात्रान् पश्यामि तथा मया नैव अनुभूतं पूर्वम्। एतादृशेषु छात्रेषु मया किञ्चित् वक्तव्यम् इति मम कृते एव आनन्दस्य एषः विषयः। वस्तुतः बौद्धिकमिदं सत्रमस्ति। अस्माभिः परस्परं विचारप्रसारः कर्तव्यः इति कृत्वा संस्कृतस्य वस्तुतः का संस्कृतम् अध्येतुं न्यूनाः आगच्छन्ति। ते च जनाः न्यूनाः सन्तोपि उत्तमाः जनाः इति वयं चिन्तयामः। किमर्थमिति चेत् अस्माकमिदं सौभाग्यं यत् यया भाषया देवाः व्यवहरन्ति स्म तया भाषया वयं चिताः। वस्तुतः अहं संस्कृतं चिनोमि, अहं संस्कृति मनसि भावना न भवेत्, अपि तु संस्कृतेन अहं चितः इति अस्माकं मनसि भावना भवेत्। तेन कीदृशी धन्यता आत्मनि अनुभूयते। अस्माकं यद्वचनमस्ति तद्वचनं देवान् प्रति अत्यन्तं शीघ्रतया गच्छति। यां भाषां मम ग्राम्यभाषां यः जनः वदति सः जनः मम कृते इतोपि अन्तरङ्गः भवति। अतः देवानां भाषां वयं वदामः इति कृत्वा देवानां कृते वयम् इतोपि प्रियतराः, अन्येभ्यः जनेभ्यः प्रियतराः स्मः। अत्र उपस्थितेषु छात्रेषु अहं येषां वचनानि श्रुतवान् एतेन श्रवणेन मया एवम् अनुमितं यत् उत्तरप्रदेश संस्कृतसंस्थानं न केवलम् उत्तरप्रदेशे वर्तमानानां संस्कृत अध्ययन इच्छूनां छात्राणां कृते उपकारं करोति एवं नास्ति, अपि तु समग्रे भारते अपि अथवा इदानीं तु अन्तर्जालव्यवस्था समग्रे विश्वे परिवर्तति इति कृत्वा समग्रे विश्वे ये जनाः वर्तन्ते तेषां समेषाम् अध्ययनाय एतत् महते मोदाय अस्माकमस्ति। भगिन्या विदुषी महोदया इदमिदानीमेव उक्तं यत् संस्कृतं नीरसमस्ति इति जनाः वदन्ति। तद्वचनं श्रुत्वा अनुक्षणं मया एकं
अनुष्टुप् एकं पद्यं झटिति इदमिदानीमेव लिखितं यत् संस्कृते सरसं सर्वं नीरसं नास्ति किञ्चन। संस्कृते यत्किमपि अस्ति तत् सर्वं सरसम् एव अस्ति, नीरसं किमपि नास्ति। यः आयुर्वेदशास्त्रं पठति सः आयुर्वेदशास्त्रेऽपि रसम् आनयति। साहित्यं तु अस्माकं सर्वतः रसवदेव अस्ति। ये जनाः व्याकरणं पठन्ति, ये जनाः व्याकरणम् अवगच्छन्ति, कथयन्ति यद् व्याकरणशास्त्रं नीरसमस्ति, ते वैयाकरणान् छात्रान् पृच्छन्तु यद् व्याकरणशास्त्रं नीरसमस्ति वा। व्याकरणं पठित्वापि यदि सूत्रस्य अवगतिः भवति, सूत्रस्य क्वचित् उदाहरणे संगतिः ज्ञायते, कश्चन प्रश्नः मनसि आयाति, तस्य समाधानं ज्ञायते चेत् यः आनन्दः मनसि आयाति सः रसः कथं वा कुत्र वा अन्यत्र प्राप्तुं शक्येत। अतः संस्कृते सरसं सर्वं नीरसं नास्ति किञ्चन। प्राप्नोत्यत्र रसं भूयः सर्वतो रसलोलुपः। रसलोलुपः यः भवति सः सर्वतः रसं प्राप्नोति। संस्कृते व्याकरणेऽपि रसं प्राप्नोति, साहित्ये दर्शनेषु वस्तुतः दर्शनानि अस्माकं यानि सन्ति तानि दर्शनान्यपि रसवन्ति सन्ति, तत्रापि महद्रसमस्ति। अतः सर्वविधं रसं वयम् अनुमातुं शक्नुमः अत्र प्राप्तुं। वाग्भिः अत्र सर्वेषां मया एवमपि अनुमितं यत् समग्रे केवलम् अत्र दक्षिणभारततः अपि जनाः सन्ति। अत्र संयुक्ता राजस्थानप्रान्ततः हरियाणाप्रान्ततः अपि सन्ति इति वस्तुतः देशमाख्याति भाषणं तेषां कदाचित् प्रान्तीयः ध्वनिः आगच्छति, तच्च परिष्कारादिना शनैः दूरीभवति, किञ्च तथा भाषणेन एवं मया अनुमितम्। संस्कृत किमर्थं वयं पठेम इति पूर्वं यदि कश्चन पृच्छति चेत् अहमेतद् वदामि यत् संस्कृतं पठित्वा यदि एवमस्ति यत् वयं संस्कृतं पठितुम् इच्छामः, यः इच्छति तस्यैव कृते संस्कृतमस्ति, यः नेच्छति वस्तुतः ग्रामेषु एवं भवति बहुत्र यत् यः छात्रः गृहे बहु उत्पातं करोति, यः एकस्य जनस्य 4 पुत्राः, 4 पुत्रेषु यः पुत्रः दुष्टतमः, अयं दुष्टः अस्ति इति कृत्वा संस्कृतगुरुकुले प्रेषयन्तु, अयं शुद्धः भविष्यति। अतः संस्कृतम् अस्माकं तादृशाणां करोति, तेपि संस्कृताः भवन्ति, तेपि गृहस्य उन्नतिं कुर्वन्ति, एवमपि अस्ति। किञ्च अहमेवं चिन्तयामि यत् तादृशाः छात्राः संस्कृतं पठित्वा तादृशाः छात्राः संस्कृतं सम्यक् पठित्वा उन्नतिं प्राप्नुवन्ति, किञ्च येषां रुचिर्न भवति ते केवलं पदविकार्जनं कुर्वन्ति, केवलं पदविका। इदानीं संस्कृतेन व्याकरणेन आचार्याः सन्ति, व्याकरणशास्त्रम् आदाय आचार्यपदविका केनचित् लब्धा, एवं केनचित् नहि, मया तु तथा जनाः तथा सन्ति ये व्याकरणविषयमादाय व्याकरणं मुख्यत्वेन आदाय आचार्यं कृतवन्तः, किञ्च एकस्यापि सूत्रस्य सम्यक् व्याख्यानं कर्तुं समर्थाः न सन्ति। तेस्तु केवलं पदविका लब्धा, तथा विधं नास्ति। अत्र ये जनाः सन्ति ते संस्कृतेन पदविकां लब्धुं यत्नं न कुर्वन्ति, अपि तु संस्कृतं सम्यक् अवगन्तुं देवैः अस्माकं भगवता श्रीकृष्णेन यदुक्तम्, अस्माकं स्मृतिषु वेदेषु उपनिषत्सु यदुक्तं तत् तयैव भाषया तथैव पठित्वा अवगन्तुं प्रयत्नं कर्तुम् अस्माकम् एषः विचारः अस्ति। अतः यः रुच्या पठति संस्कृतं, रुचिमुत्पाद्य यत् अहम् इदानीं संस्कृतं किञ्चित् पठेयं, संस्कृतं पठित्वा संस्कृतभाषायाः अवगमनेन तत् साहित्यं संस्कृतभाषयैव पठित्वा अवगच्छेयम्। यतोहि
संस्कृतभाषायां यद् ज्ञानमस्ति तद् ज्ञानं भाषान्तरेण अनूदितं यदि भवन्तः पठन्ति तर्हि तावन्तं रसं प्राप्तुं न शक्नुवन्ति। संस्कृतभाषायाः ये शब्दाः सन्ति ते शब्दाः यदि भाषान्तरेण हिंदी भाषया वा बंगभाषया वा मराठी प्रभृतिभिः भाषाभिः यदि अनुदिताः भवन्ति चेत् तादृशः भावः नैव आयाति। अर्थस्तु आयाति किञ्च भावः नैव आयाति। अहं शृङ्गगिरेः शङ्कराचार्यवर्यान् शृणोमि स्म। तर्हि तैः एकम् उदाहरणम् उक्तं यत् विज्ञानशाकुन्तले एकः प्रसङ्गः आयाति कालिदास यत् सर्वदमनः अस्ति। सर्वदमनं जानन्ति भवन्तः, दुष्यन्तस्य पुत्रः। सः सर्वदमनः क्रीडति। तस्य पुरतः कयाचित् एवम् उक्तं मयूरं दृष्ट्वा। मयूरः अस्ति, एकश्चन मयूरः तत्र वने अस्ति। मयूरश्च सः नृत्यति। तं नृत्यन्तं मयूरं दृष्ट्वा काचित् वदति यत् शकुन्तलावण्यं पश्य, शकुन्तलावण्यं प्रेक्षस्व इति अस्ति तत्र। प्रेक्षस्व। इदानीं शकुन्त इत्युक्ते मयूरः, तस्य लावण्यं तस्य सौन्दर्यं पश्य इति तात्पर्यम्। एतत् तात्पर्यं यथा संस्कृतभाषया अत्र यः रसः अस्ति, या च अर्थानुभूति, यच्च भावगाम्भीर्यम् अस्ति, यथा संस्कृतभाषया अवगन्तुं शक्यते तथा अन्यया भाषया अनुवादे सति नैव अवगन्तुं शक्यते। एतत् शकुन्तलावण्यं प्रेक्षस्व इति अस्ति माता, यतोहि शकुन्तलावण्यम् इति शब्दे शकुन्तला इति शब्दः अपि आयाति। एवं कथं वा अन्यया भाषया अस्य भावस्य अनुवादः कर्तुं शक्येत। अतः संस्कृते यत् ज्ञानमस्ति तस्य ज्ञानराशेः आजीवनं यदि आजीवनं किं वै अस्माकं जन्मान्तराणि बहूनि भवेयुः। प्रत्येकं जन्मनि यदि संस्कृतं पठामः चेदपि संस्कृते वर्तमानस्य ज्ञानराशेः पारं गन्तुं न शक्नुमः। तर्हि तस्य ज्ञानामृतसमुद्रस्य यावदपि अमृतं लभेत तावदस्माकं श्रेयस्कराय अस्माकं संस्कृतसाहित्ये प्राप्यन्ते। केवलं प्रवर्तते। तावत् विज्ञानम् अस्माकं ऋषिभिः कथं चिन्तितं स्यात्, कथं वा तैः एवं विधं चिन्तनं कृतं स्यात् तैः। एवम् अपि भवन्तः मनसि अवधारयन्तु यत् इदानीं तु वैज्ञानिकानां पार्श्वे विविधानि उपकरणानि सन्ति। ते विविधानाम् उपकरणानां प्रयोगं कृत्वा समग्रे ब्रह्माण्डे किं किम् अस्ति इति इदानीं ज्ञातुं शक्नुवन्ति। किञ्च 2000 वर्षेभ्यः प्राक् 3000 वर्षेभ्यः प्राग् वा यदा एवं विधानि साधनानि नासन् तदा कथम् अस्माकम् आचार्यैः तेषां ग्रहाणां तेषां नक्षत्राणां साक्षात्कारः कृतः स्यात् एवं चिन्तयन्तु। यत् कथं वा तैः तादृशस्य गणितस्य आविष्करणं कृतं स्यात् यद् गणितम् अद्यापि आधुनिकगणितापेक्षया श्रेष्ठं प्रतिभाति। अद्यत्वे अहं खगोलविज्ञानं प्रति किञ्चित् अनुसन्धानं कुर्वन् वर्तते। खगोलं
वस्तुतः केवलं लक्षशः किं कोटिशः नक्षत्राणि तारक अवलोक्यन्ते, वयं पश्यामः। तेषां प्रत्येकस्यापि गतिः, तेषां प्रत्येकस्यापि स्थितिः सुनिश्चिता भवति। ते सूर्यस्य भ्रमणं कुर्वन्ति वा अथवा अन्यत्र तेषामपि ग्रहाणां कश्चन उपग्रहः एवमस्ति। तर्हि कथम् अस्माकं पूर्वजैः ऋषिभिः एवं ज्ञातं स्यात् यत् सूर्यस्य समीपतमवर्ती ग्रहः बुधः इति कथं ज्ञातं स्यात्? इदानीं तु विज्ञानम् अस्माकं यद् विज्ञानमस्ति, आधुनिकं विज्ञानमस्ति, तत् स्वीकरोति यत् सूर्यस्य निकटतमवर्ती ग्रहः बुधः। किञ्च अस्माकं पूर्वजैः 2500 पूर्वमेव तथा लिखितं। कथं लिखितं स्यात्? एवम् अनुमानं कुर्वन्तु, एवं चिन्तयन्तु। ततः परं शुक्रः, ततः परं पृथिवी, एवं कथं गणना कृता स्यात्? अन्यच्च एवं ज्ञातमपि स्यात् कथञ्चित्। तर्हि यः बुधग्रहः अस्ति सः एतावत्सु दिनेषु एकं भ्रमणं करोति, चन्द्रः एतावत्सु दिनेषु पृथिव्याः एकं भ्रमणं करोति। कथं वा एवं विज्ञानं तैः अर्जितं स्यात्? अतः यत् भौतिकं विज्ञानमस्ति, अद्यतनीनं यद् भौतिकं विज्ञानमस्ति, आधुनिकं विज्ञानमस्ति, तदस्माकं विज्ञानापेक्षया यदि अस्माकं संस्कृते यद् विद्यते विज्ञानं तत् पर्वताकारं चेत् अद्यतनं विज्ञानम् अणुवाकारमस्ति इति वयं चिन्तयामः। यतोहि अद्यतनं विज्ञानं केवलं दृष्टम् एव, प्रत्यक्षेण दृष्टं यद्भवति तदेव स्वीकरोति। अस्माकं योगिनां तु प्रत्यक्षात् अपि वरम् एकं योगजप्रत्यक्षमासीत्। योगजप्रत्यक्षं दर्शनशास्त्रेषु प्रत्यक्षस्यापि सन्निकर्षाः द्विविधाः। एकः सन्निकर्षः लौकिकः, एकः सन्निकर्षः अलौकिकः इति वर्णितः अस्ति। अलौकिकः सन्निकर्षः योगिनां भवति। ते योगेन योगसिद्ध्या समग्रस्य ब्रह्माण्डस्य रहस्यं ज्ञातुं प्रभवन्ति। तथा विधं विज्ञानम् आसीत् अस्माकं ऋषीणाम्। अत एव तैः तथा लिखितं यथा इदानीमपि विज्ञानं तदेव स्वीकरोति। एवमस्ति। केवलं तदेव नहि, वैद्याः अहं तु यूट्यूब् माध्यमेन पाठयन् भवामि, तत्र कमेण्ट् जनाः कुर्वन्ति, तेन मया एवं ज्ञायते यत् वैद्याः अपि बहवः सन्ति ये सेवानिवृत्ताः सन्ति, स्वस्य गृहे उपविश्य संस्कृतव्याकरणं पठन्ति। तेन संस्कृतस्य ज्ञानं भवेत्, संस्कृते च ज्ञाते पुनः संस्कृते एकं तादृशं शास्त्रमस्ति यत् स्पष्टतया वदति यत् कस्यापि रोगस्य उपचारः भवितुम् अर्हति, किञ्च तस्य विज्ञानस्य अद्यत्वे ह्रासः दृश्यते। अद्यत्वे अयोग्याः ये जनाः सन्ति, ये जनाः तं शास्त्रं सम्यक् न जानन्ति, ते जनाः तस्य शास्त्रस्य उपयोगं कुर्वन्ति इति कृत्वा, तथैव ज्योतिषशास्त्रस्यापि अस्ति। ये जनाः सम्यक्तया ज्योतिषशास्त्रं न जानन्ति, ते जनाः आजीविकाचालनार्थं ज्योतिषशास्त्रस्य उपयोगं कुर्वन्ति इति कृत्वैव ज्योतिषशास्त्रस्यापि ह्रासो दृश्यते। किञ्च एतत् सर्वं वैज्ञानिकमस्ति, सर्वं स्वीकार्यमस्ति। अहं किं वदामि यत् जनैः, अस्माकं जनैरेव ह्रासः कृतः, अस्माकं जनैरेव। अतः संस्कृतपठनस्य एतदपि अस्माकं लक्ष्यं भवेत् यत् संस्कृते विद्यमानस्य ज्ञानराशेः प्रकाशनं। संस्कृते विद्यमानस्य ज्ञानराशेः यदि वयं जानीमः चेदेव खलु अस्माकं या परम्परा आयाति, ये युवानः अस्माकं
वृद्धावस्थायाः परं ये युवानः भविष्यन्ति तान् प्रति कथं सः ज्ञानराशिः गच्छेत् इत्यर्थं यत्नः अस्माभिः कर्तव्यः। अत एव एवं विधस्य ज्ञानराशेः पूर्वम् अध्ययनमेव न भवति चेत् कथं प्रचारः भवितुमर्हति। नैषधीयचरितकारेण अधीतिबोधाचरणप्रचारणैः इति उक्तमस्ति। अध्ययनं भवतु, अध्ययनात् परं तस्य विषयस्य बोधः भवतु, बोधानन्तरं सः विषयः अस्माकम् आचरणे आगच्छेत्, तदनन्तरं प्रचारः भवति। अतः यदि अनुपमस्य अद्वितीयस्य ज्ञानराशेः विज्ञानराशेः प्रचारः प्रसारः अपेक्षितः आवश्यकः, यदि च आधुनिकं विज्ञानम् अहम् एवं वदामि यद् आधुनिकं विज्ञानमस्ति तद् विज्ञानं नास्ति, तत् काल्पनिकमस्ति। आधुनिकं विज्ञानम् एवं स्पष्टं वदामि, किमर्थं काल्पनिकं? कल्पनया एव सर्वं कुर्वन्ति। एवं कथम्? अद्य एवं चिन्तयन्तु यत् बिग् बैंग् थियरी अस्ति, अन्यच्च न्यूटन् इत्यनेन जनेन ये नियमाः आविष्कृताः सन्ति ते नियमाः सन्ति। कश्चन जनः अद्य आगत्य शोधं करोति, पुनः नूतनं नियमम् आविष्करोति, कथयति न्यूटनेन एतद् यद् उक्तं तद् असमीचीनं चेत् गतम्। एवं बहु नूतन विचाराः आयन्ति, पुरातनाः विचाराः त्यज्यन्ते। अतः पुरातनाः याः कल्पनाः सन्ति ताः कल्पनाः विनष्टाः भवन्ति। पूर्वं परमाणुः यः परमाणुः अस्ति सः परमाणुः अविभाज्यः पदार्थः भवति इति केनचित् उक्तम्। अनन्तरं कश्चित् आगतः कथयति यत् तस्य विभाजनं भवितुमर्हति इलेक्ट्रान् न्यूट्रान् प्रोटान् इत्यादि रूपेण। तर्हि पुरातनस्य यः सिद्धान्तः आसीत् सोऽपि काल्पनिकः, सोऽपि व्यवगतः। एवं आधुनिकं यद् विज्ञानमस्ति तस्मिन् विज्ञाने यदि कश्चन नूतनः आगत्य किञ्चित् नूतनं प्रस्तावं ददाति, किञ्चित् नूतनं प्रस्तावं साधयति, किञ्चित् नूतनं विचारम् उपस्थापयति चेत् पुरातनस्य सिद्धान्तस्य सर्वथा अपाकरणं भवति। किञ्च अस्माकं वेदे यद् विज्ञानम् उक्तमस्ति, अस्माकम् उपनिषत् साहित्ये यद् विज्ञानम् उक्तमस्ति तस्य साहित्यस्य अपाकरणं कथमपि भवितुं नार्हति। तत्र यदुक्तं तत् सर्वथा केनापि अनुचितम् इति वक्तुं नैव शक्यते। अन्ते विज्ञानं कथमपि अन्वेषणं कुर्यात्, कियदपि अन्वेषणं कुर्यात्, तदेव सत्यम् आविष्करिष्यति विज्ञानं सिद्धान्तरूपेण, यदस्माकं वेदेषु यदस्माकम् उपनिषत्सु प्राप्यते। एवं मन्ये अस्य व्याख्यानस्य कालः 9:00 यावदेव अस्ति इति कृत्वा अधिकं कालं न गृह्णामि अहम्। अन्येषामपि यदि चेत् केषाञ्चन कश्चन प्रश्नः अस्ति चेत् स्वीयं विचारम् अथवा किञ्चित् प्रष्टुं ये इच्छन्ति चेत् ते अवश्यं कथयेयुः। अहं प्रयासं करिष्यामि यत् भवतां किञ्चित् उत्तरं दातुं प्रभवेयम्। माम् अत्र वक्तुम् अवसरं दत्तवद्भ्यः, अत्र अस्माकं मित्रवर्येभ्यः ये संस्कृतप्रचारे दत्तचित्ताः सन्ति तेभ्यः सर्वेभ्यः धन्यवादम् उक्त्वा सनति अहं स्वीयं वाग्व्यापारम् उपसंहरामि। नमो नमः। जी, महाभागानं वचनं श्रुत्वा वयं धन्याः। सामान्यरूपेण किञ्चिदहं वक्तुमिच्छामि। अस्माकं गुरुचरणाः वदन्ति स्म यत् आधुनिकं विज्ञानं किमस्ति, पुनः वैदिकविज्ञानं किमस्ति, द्वयोः मध्ये कः भेदः अस्ति। तु ते वदन्ति स्म यत् सामान्यरूपेण एकः वृक्षः अस्ति, वृक्षः दृश्यते, अतः सामान्यजनाः वृक्षस्य शाखां पश्यन्ति, पत्रं पश्यन्ति, ते सामान्याः सन्ति। ये परिश्रमेण कार्यं कुर्वन्ति, अधः गच्छन्ति, भूमौ गच्छन्ति, भूम्याः कूर्दनं कुर्वन्ति, जडं प्राप्नुवन्ति, ते आधुनिकाः वैज्ञानिकाः। परिश्रमेण ते जडं प्राप्नुवन्ति। किन्तु अस्माकं वेदेषु यद् लिखितमस्ति
तद् किमस्ति यः बीजस्य वपनं कृतवान् अस्ति, अधुना तु बीजमपि तत्र नास्ति, केवलं जडमेव अस्ति। तु यः बीजस्य वपनं कृतवान् अस्ति अस्माकं पितामहः प्रपितामहः, ते वदन्ति यत् अत्र अहं बीजवपनं कृतवान्, अतः अत्र वृक्षः आगतः। तु अहं चिन्तयामि तु तदेव अस्ति। महोदयाः उक्तवन्तः, महाभागानां वचनं श्रुत्वा वयं धन्यधन्याः गदगदाः। इतः परम् अस्माकं प्रशिक्षकाः सन्ति, अस्माकं अग्रचरणाः श्रीमन्तः श्री डॉक्टर सत्यप्रकाश महाभागाः। ते महाभागाः निवेद्यन्ते यत् समागतानां समेषाम् अतिथीनां धन्यवादं ज्ञापयितुम् अहं निवेदयामि डॉक्टर सत्यप्रकाश मिश्र महाभाग। सत्यप्रकाश महोदय अस्ति वा अत्र? मंगलानां च कर्ता वर्णानामर्थसंघानां रसानां छन्दसामपि मंगलानां च कर्तारौ वन्दे वाणी विनायकौ। सर्वेभ्यो नमो नमः। अद्य अस्माकं महत् सौभाग्यम् अस्ति अत्र संस्कृतानुरागिणाम् एकं सुन्दरं सम्मेलनं बौद्धिक सत्रस्य नाम्ना प्रचलति। बौद्धिकं सर्वं बौद्धिकं तु वस्तुतः अस्माकं हृत्सु वसति एव। यथा अत्र उक्तं सर्वविध अतीव प्रियतमं किं भवति? देवत्वं प्राप्तुं देवभाषा पठनीया इत्यादि। अत्र वयं श्रुतवन्तः। धन्यवादाः महोदयेभ्यः। अस्माकं मध्ये विराजमानाः सन्ति राजकीय महाविद्यालय पचवस् बस्ती जनपदस्य आचार्यप्रवराः श्रीमन्तः अरुण पाण्डेय महोदयाः। तेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। अत्र संपूर्ण प्रदेशे अपि तु समग्र देशे, न केवलं देशे विदेशेषु अपि संपूर्ण विश्वे संस्कृतस्य प्रचार प्रसार सर्वत्र भवति। मान्याः उत्तर प्रदेश राज्यस्य मुख्यमंत्री महोदय जी योगी आदित्यनाथ महोदयेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। येषां शुभेच्छया सर्वत्र संस्कृत प्रचार प्रसार कार्यम् उत्तर प्रदेश सर्वकाराधीन उत्तर प्रदेश संस्कृत संस्थानेन सर्वत्र एतत् कार्यं सञ्चाल्यते। तत्र मान्य निदेशकाः महोदयाः सन्ति। श्रीमन्तः विनय श्रीवास्तव महोदयाः। तेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। पुनश्च संस्थाने प्रशासनिक अधिकारिभ्यः धन्यवादं विज्ञापयामि। एषा योजना याः समग्रं
पर्यवेक्षणं या महोदया करोति डॉक्टर चंद्रकला शाक्या महोदयायै अहं धन्यवादं विज्ञापयामि। एतादृशं सुन्दरं प्रशिक्षणं सर्वत्र प्रचाल्यते। येषां नेतृत्वे श्रीमन्तः सुधिष्ठमहोदयाः सन्ति। प्रशिक्षणप्रमुखेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। पुनः तत्र एतादृशं प्रबन्धनं सुन्दरं प्रबन्धनं ये कुर्वन्ति समन्वयकगणाः सन्ति। श्रीमान् धीरज मैथाड़ी महोदयाः, श्री दिव्यरंजन महोदयाः, सुश्री राधा शर्मा महोदयाः, एतेभ्यः हार्दं धन्यवादं विज्ञापयामि। अत्र समुपस्थिताः सन्ति मादृशाः उत्तमाः प्रशिक्षकाः। श्रीमान रंजित तिवारी महोदय, अमित सामवेदी महोदय, श्रीमान गणेश द्विवेदी महोदय, एतेभ्यः सहकृतवद्भ्यः अहं हार्दं धन्यवादं विज्ञापयामि। पुनश्च अत्र अस्याः योजनायाः प्राणभूताः ये प्रशिक्षकाः सन्ति तेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। पुनश्च अन्ये जनाः अपि समुत्साहिनः जनाः, संस्कृतानुरागिणः जनाः अत्र उपस्थिताः सन्ति। संस्कृतं वस्तुतः भारतस्य सर्वेषु जनेषु अन्तरूपेण विद्यते। सर्वे संस्कृते सर्वेषां प्रीतिः भवति, ये वदन्ति अथवा न वदन्ति, परन्तु ये संस्कृते रुचिं धरन्ति तेभ्यः सर्वेभ्यः अहं हार्दं धन्यवादं विज्ञापयामि। एते सर्वे स्वस्य अमूल्यस्य समयस्य अत्र सदुपयोगं कुर्वन्ति। अस्तु, सर्वेभ्यः पुनः एकवारं धन्यवादं विज्ञापयामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः। अस्माकं सर्वेषां धन्यवादं अस्माकं सर्वेषां सर्वान् प्रति धन्यवादं ज्ञापितवन्तः सन्ति मान्याः सत्यप्रकाश मिश्रेभ्यः धन्यवादं ज्ञापयामि। इमे महाभागाः परिचयं ददामि। बहुभ्यः वर्षेभ्यः संस्कृतभारत्याम् एकं विश्वव्यापी संघटनमस्ति। संस्कृतमातुः सेवायां भवति सर्वदा निरतः भवति। तस्मिन् संघटने सम्पूर्णं जीवनमपि वक्तुं शक्नुमः। दत्तवन्तः सन्ति, तादृशाः सन्ति महाभागाः। इतः परम् अहं शान्तिपाठं वक्तुं हरिवल्लभा महोदयं निवेदयामि। यः शान्तिपाठं करोतु। निवेदनमस्ति। वस्तुतः महोदयानाम् उद्बोधनं श्रुत्वा वयं सर्वेपि गद्गदाः प्रसन्नाः। तो महोदयानां कोटिशः धन्यवादाः। पुनश्च एकं निवेदनमस्ति, यतोहि यत् महोदयस्य पार्श्वे वस्तुतः समयः न भवति, तथापि महोदयः अस्माकं कृते समयं दत्तवन्तः। तो तर्हि एकं निवेदनमस्ति, यदि महोदय पुनः कदापि यदि भवतः पार्श्वे समयः भवेत् चेत् अस्माकं कृते पुनः आशीर्वचनरूपेण आगच्छन्तु। द्वितीयं महोदयस्य सः समयः यद् भवति 8तः 9 पर्यन्तं महोदय लैव् आगच्छन्ति, किन्तु तथापि तस्मात् समयं निष्कास्य अस्माभिः दत्तवन्तः। आम्, 8तः 9 पर्यन्तं महोदय सर्वदा यूट्यूब् उपरि लैव् भवन्ति, किन्तु अहम् उक्तवन्तः अस्तु अहम् अवश्यमेव आगमिष्यामि। महोदयस्य कृते अस्माकं पक्षतः अपि संस्थानपक्षतः बहुशः धन्यवादाः। वस्तुतः आगतवन्तः महोदय, अहं तु पुनः प्रतिदिनं पश्यामि।
भवन्तः अवसरं दत्तवन्तः एतत् मम कृते गौरवास्पदमस्ति एतदेव। महोदय अस्माकं सौभाग्यमस्ति महोदय भवन्तः आगतवन्तः बहुतः धन्यवादः। अस्तु जी हरिवल्लभ संस्थानगीतिकाम्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः सर्वेभ्यो पुनर्मिलामः। नगरे नगरे नमो नमः सर। नमो नमः पुनर्मिलामः। एका सूचना हरि ओम ध्यानेन शृणुमः। एका सूचना अस्ति ध्यानेन शृणुमः। ध्यानपूर्वकं वयं कुर्मः। सूचना एषा अस्ति यत् येन लिङ्क् माध्यमेन वयं विगतेभ्यः दिनेभ्यः पठितवन्तः स्व आरभ्य तेन लिङ्क् माध्यमेनैव वयं पठामः। नमो नमः शुभरात्रि। सर्वेभ्यः धन्यवाद। नमो नमः अस्तु सर्वेभ्यो नमो नमः। भवन्तः सर्वे गन्तुमर्हन्ति। नमो नमः महोदय। नमो नमः नमो नमः नमो नमः सर्वेभ्यो नमो नमः। शोभनं। नमः।